तस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्थिरो दधितदेव भवत्प्रभावात् उद्यत्स्वयूथ्यकलहा दितिजा बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरां त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुला प्रदिययुस्त्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामिति आरूढरागविवशानभियाचतो मून् विश्वस्यते मयि कथं कुलटास्मि दैत्या इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधा कलशमेषु ददत्सु सा त्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेदविनिवेशित देवदैत्या लीलाविलासगदिभिः समदासुधां ताम् अस्मास्वियं प्रणयिनीत्य सुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्थपरिपीतसुतं व्यलावीः त्वत्तः सुधाहरणयोग्यफलं परेषु दत्वागते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथ मूर्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथमालिमुखाञ्जगन्धः शक्रो जखान बलिजम्भवलान् सपागान् शुष्कार्द्रदुष्करवधे नमुचौचलूने फेनेन नारदगिरा न्यरुणोरणं तम् योषावपुर्दनुजमोहनमाहितं ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैः समं गिरिजया च गतपदं ते स्तुत्वा ब्रवीदभिमतं त्वमथोतिरोधाः आरामसीमनि च कन्दुकघातलीला लोलायमाननयनां कमनीं मनोज्ञां त्वामेष वीक्ष्य विगलद्वसनां मनोभू वेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवो वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।